दशकं 60 गोपीवस्त्रापहरणं मदनादुरचेतसोन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्षो गिरिजां समार्चिजन् तव नाम कथारथासमं सुदृश प्रातरुपागदानदीम् उपहार शतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलो नदीतटं समयासीतदनुग्रहेच्छया नियमावसितो निजाम्बरं तडसीमन्यवमुच्य तास्तदा यमुनाजलखेलनाकुलाः पुरतस्त्वाम् अवलोक्य लज्जिताः त्रपयानमिदाननास्वधो वनिता स्वम्बरजालमन्दिके निहितं परिगृह्य भूरुहो विडवं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं व सुदृशो यथायथम् इति नर्म मृदुस्मिते त्वयि ब्रुवति व्यामुमुखे वधूजनैः अयि जीवचिरं किशोरनः तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजे क्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्षताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदामुदा विदितं ननु वो मनीषितं वदिदारस्त्विह योग्यमुत्तरं यमुनापुलिने सचन्द्रिकाः क्षणदायेत्यबलास्त्वमूजिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयात् अयि वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवी विपिनान्तेषु पुरेषु सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिं कात्यायनि महामाये महायोगिन्यधीश्वरी नन्दगोपसुतं देवी पतिं मे गुरुते नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।